आज का यह परम ज्ञान आपको केवल धनवान नहीं बल्कि शिव कृपा से ऐश्वर्यवान बनाने वाला है भक्तों, क्योंकि आज का यह मंत्र कैलाश के स्वामी और तीनों लोकों के ईश्वर भगवान शिव के सब कुछ देने वाले स्वरूप का आह्वान है। यह अक्षय खजाना प्रदान करने वाला महामंत्र आपके जीवन को इस प्रकार पवित्र कर देगा कि यह चमत्कारी शिव मंत्र बजाते ही धन दौलत पैसा आपके पास आने लगेगा और आप भी अमीर बन जाएंगे। इसके लिए आपको इस मंत्र पाठ की ध्वनि को श्रवण करना है, क्योंकि वेदों में वर्णित है कि भगवान शिव गरीबी का विनाश करके सभी फलों को सिद्ध करने वाले देवता हैं। यह दैवीय शक्ति आपके भंडार घर में इकट्ठा किए हुए धन को रात दिन स्थापित करने के लिए द्वार खोलती है। इस मंत्र की सबसे बड़ी विशेषता यह है कि यह एक बार के श्रवण से ही सबसे अच्छा भाग्य और संपन्नता को आपके जीवन में एक पल में स्थापित करने की क्षमता रखता है। यह तत्काल सभी कमी और हानि को आपके जीवन चक्र से समाप्त करता है। इसलिए इस चमत्कारी साधना को अपने जीवन में एक बार जरूर अपनाइए। इसे पूर्ण ज्ञान और सच्चे विश्वास के साथ ग्रहण कीजिए और इस मंत्र पाठ को संख्या के अनुसार पूरा 108 बार सुनकर अनुभव कीजिए कि कैसे आपका जीवन धन और शिव की अनंत कृपा से परिपूर्ण हो जाता है। सच्चे मन और पूरी श्रद्धा से पूरा श्रवण करें। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं। संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय। संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ। नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय। तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय। सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय। सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय। तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय। सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय। सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय। तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय। सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय। सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय। तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय। सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय। सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय। तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय। सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय। सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय। तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय। संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ। नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय। संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं। संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ। नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय। संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ। नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ। नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं। संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः। शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय। संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णतां च निर्दह निर्दह संचयित वित्तम अहर्निशं मम कोष्ठागारे संस्थापय संस्थापय तत्कालं सर्व अभावं क्षतिं मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभं सुखादिं च निरन्तरं संसिञ्चय संसिञ्चय सर्वोत्तम भाग्यं वृद्धिं च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम् अभिवर्षणम् स्वाहा। ॐ। नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय। तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय। सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय। सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय। तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय। सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय। सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय। तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय। सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय। सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय। तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय। सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय। सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। ॐ नमः शिवाय कैलासपतये त्रिनेत्र विश्वेश्वराय अक्षयकोश प्रदाताय दारिद्र्य विनाशक सर्वफल सिद्धये मम संपत्ति विनष्टम अपूर्णताम च निर्दह निर्दह संचयित वित्तम अहर्निशम मम कोष्ठागारे संस्थापय संस्थापय। तत्कालम सर्व अभावम क्षतिम मम जीवन चक्रात् प्रवीरमय प्रवीरमय अनन्तः लाभम सुखादिम च निरन्तरं संसिञ्चय संसिञ्चय। सर्वोत्तम भाग्यम वृद्धिम च मम संसारे एक क्षणेन प्रतिरूपय प्रतिरूपय। सकल ऐश्वर्य सिद्धये भूतनाथ कृपां मम मस्तके अभिवर्षणम अभिवर्षणम स्वाहा। अगर यह मंत्र आपको प्रभावी लगा हो तो इस मंत्र को लाइक शेयर करें और अगर आप इस दरबार में पहली बार पधारे हैं तो इस चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजाएं और सदा देवाधिदेव महादेव के अक्षय आशीर्वाद से जुड़े रहें भक्तों।